श्रीगुरुभ्यो नमः। दशश्लोकी। न भूमिर्न तोयं न तेजो न वायुः न खं नेन्द्रियं वा न तेषां समूहः। अनैकान्तिकत्वात् सुषुप्त्येकसिद्धः तदेको वशिष्ठः शिवः केवलोऽहम्। तदेको वशिष्ठः शिवः केवलोऽहम्। न वर्णा न वर्णाश्रमाचारधर्माः न मे धारणाध्यानयोगादयोऽपि। अनात्माश्रयाहं ममाध्यासहानात् तदेको वशिष्ठः शिवः केवलोऽहम्। तदेको वशिष्ठः शिवः केवलोऽहम्। न माता पिता वा न देवा न लोकाः न वेदा न यज्ञा न तीर्थं ब्रुवन्ति। सुषुप्तौ निरस्तातिशून्यात्मकत्वात् तदेको वशिष्ठः शिवः केवलोऽहम्। तदेको वशिष्ठः शिवः केवलोऽहम्। न साङ्ख्यं न शैवं न तत्पाञ्चरात्रं न जैनं न मीमांसकादेर्मतं वा। विशिष्टानुभूत्या विशुद्धात्मकत्वात् तदेको वशिष्ठः शिवः केवलोऽहम्। तदेको वशिष्ठः शिवः केवलोऽहम्। न चोर्ध्वं न चाधो न चान्तर्न बाह्यं न मध्यं न तिर्यं न पूर्वापरादिक्। वियद्व्यापकत्वादखण्डैकरूपः तदेको वशिष्ठः शिवः केवलोऽहम्। तदेको वशिष्ठः शिवः केवलोऽहम्। न शुक्लं न कृष्णं न रक्तं न पीतं न कुब्जं न पीनं न ह्रस्वं न दीर्घम्। अरूपं तथा ज्योतिराकारकत्वात् तदेको वशिष्ठः शिवः केवलोऽहम्। तदेको वशिष्ठः शिवः केवलोऽहम्। न शास्ता न शास्त्रं न शिष्यो न शिक्षा न च त्वं न चाहं न चायं प्रपञ्चः। स्वरूपावबोधो विकल्पासहिष्णुः तदेको वशिष्ठः शिवः केवलोऽहम्। तदेको वशिष्ठः शिवः केवलोऽहम्। न जाग्रन्न मे स्वप्नको वा सुषुप्तिः न विश्वो न वा तैजसः प्राज्ञको वा। अविद्यात्मकत्वात्त्रयाणां तुरीयः तदेको वशिष्ठः शिवः केवलोऽहम्। तदेको वशिष्ठः शिवः केवलोऽहम्। अपिव्यापकत्वातितत्त्वप्रयोगात् स्वतः सिद्धभावादनन्याश्रयत्वात् जगत्तुच्छमेतस्तमस्तं तदन्यत् तदेको वशिष्ठः शिवः केवलोऽहम्। तदेको वशिष्ठः शिवः केवलोऽहम्। न चैकं तदन्यद्वितीयं कुतः स्यात् न वा केवलत्वं न चाकेवलत्वं न शून्यं न चाशून्यमद्वैतकत्वात् कथं सर्ववेदान्त सिद्धं ब्रवीमि कथं सर्ववेदान्त सिद्धं ब्रवीमि।